नमस्सर्वेभ्यः अष्टाध्यायी कक्षार्थं स्वागतम्। येनाक्षरसमां नाजमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। येन धौतागिरः पुंसां विमलैः शब्दवारिभिः तमश्चाज्ञानदं भिन्नं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। अथ माहेश्वराणि सूत्राणि अयूण ऋल्लुक एवं अयौच हयवरट लण यमगणनम जभञ घढ धष जपगढ दश ख फ छ ठ थ चट तव कपय शशसर हल इति माहेश्वराणि सूत्राणि। अथ सप्तमोऽध्यायः द्वितीयः पादः। कल्याणी भगिनी अनुवदति वा? इत्सनिवा इत्सनिवा लिंसि चोरात्मने पदेषु लिंसि चोरात्मने पदेषु लिंसि चोरात्मने पदेषु ऋतश्च संयोगादेः ऋतश्च संयोगादेः ऋतश्च संयोगादेः स्वरति सूति सूयति धूयूदितो वा स्वरति सूति सूयति धूयूदितो वा स्वरति सूति सूयति धूयूदितो वा रथादिभ्यश्च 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 निरहकुश निरहकुशः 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 इन्निष्ठायाम् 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 तीशसहलुभरुषरिषः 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 सनीवन्तर्धभ्रश्चदम्भुश्रिसृयूर्णुभरज्ञपि सनाम् सनीवन्तर्धभ्रश्चदम्भु श्रीस्वृयूर्णुभरज्ञपि सनाम् सनीवन्तर्धभ्रश्चदम्भु श्रीस्वृयूर्णुभरज्ञपि सनाम् क्लिशक्त्वानिष्ठजोः क्लिशक्त्वानिष्ठयोः क्लिशक्त्वानिष्ठयोः पूंगश्च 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 वसति क्षुधोरिट वसति क्षुधोरिट वसति क्षुधोरिट अञ्चे पूजायाम् अञ्चे पूजायाम् अञ्चे पूजायाम् लुभो विमोहने लुभो विमोहने लुभो विमोहने जृव्रश्च्योक्त्वि जृव्रश्च्योक्त्वि जृव्रश्चो व्रश्च्योक्त्वि उदितो वा उदितो वा उदितो वा सेसिचि कृतचृतच्छृदनृतत्रिदः सेसिचि कृतिचृतच्छृदनृ सेसिचि कृत सेसिचि कृतचृतच्छृदनृतः सेसिचि कृतच्छृतच्छृदनृतः सेसिचि कृतच्छृतच्छृतनृतः गमेरिट् परस्मै पदेषु गमेरिट् परस्मै पदेषु गमेरिट् परस्मै पदेषु नवृद्भ्यश्चतुर्भ्यः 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 तासि च क्लृपः तासि च क्लृपः तासि च क्लृपः अचस्तास्वत्थल्यनिटो नित्यम् अचस्तास्वत्थल्यनिटो नित्यम् अचस्तास्वत्थल्यनिटो नित्यम् उपदेशे त्वतः
उपदेशे ऋतो ऋतो भारद्वाजस्य बभूथा ततन्थजगृम्भववर्धेति निगमे। बभूथातन्थजगृम्भववर्थेति निगमे बभूथा ततन्थ विभाषासृजिदृशोः विभाषासृजिदृशोः इडत्यक्तिव्ययतीनाम्। इडत्यर्थिव्ययतीनाम् वस्वेकाजाद्घसाम् वस्वेकाजाद्घसाम् विभाषागमहनविदविशाम् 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 सनिंससनिवांसम् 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 ऋद्घनोस्ये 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 अञ्जेस्तिचि अञ्जेस्सिचि अञ्जेस्सिचि सुसुधूंभ्यः परस्मैपदेषु स्तुसुधूभ्यः परस्मैपदेषु स्तुसुधूभ्यः परस्मैपदेषु यमरमनमातां सक्च यमरमनमातां सक्च यमरमनमातां सक्च स्मिपूङ्ग्रञ्ज्वशां सनि स्मिपूङ्ग्रञ्ज्वशां सनि स्मिपूङ्ग्रञ्ज्वशां सनि किरश्च पञ्चभ्यः किरश्च पञ्चभ्यः किरश्च पञ्चभ्यः रुदादिभ्यः सार्वधातुके रुदादिभ्यः सार्वधातुके रुदादिभ्यः सार्वधातुके ईशस्से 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 ईडजनोद्ध्वे च ईडजनोर्ध्वे च ईडजनोर्ध्वे च लिङ्गस्सलोपोऽनन्त्यस्य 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 अतो येयः अतो येयः अतो येयः आतोङितः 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 धन्यवादः महोदय।